इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। पश्चिम एशियायां वर्धमानस्य अवसादस्य मध्ये 46,000 मेट्रिक टन परिमितं द्रवीकृत पेट्रोलियम वातेन्धनं परिवहन भारतीय मालवाहकपोतः नन्दादेवी ह्यः प्रातः कतर देशात् प्रस्थाय होर्मुझ जलडमरु मध्यं पारं कृत्वा गुजरात राज्यस्य देवभूमि द्वारका मण्डले स्थितं वाडिनार पोताश्रयं सुरक्षिततया प्राप्तवान्। दीनदयाल पोर्ट अथॉरिटी इत्यस्य अध्यक्षः सुशील कुमार सिंहः वाडिनार नगरे एकस्य विशालस्य शिप टू शिप इति एलपीजी स्थानान्तरणाभियानस्य आरम्भं घोषितवान्। श्रीसिंहः अवदत् यत् नन्दादेव्यां विद्यमानः एलपीजी लघुपोतेषु स्थानान्तरितः भविष्यति, येन सह तमिलनाडु राज्यस्य एन्नोर तथा पश्चिम बंगालस्य हल्दिया पर्यन्तं प्रेषयितुं शक्ये। उल्लेखनीयं वर्तते यत् परह्यः एव कतर देशात् एलपीजी नीत्वा आगतः अन्यः भारतीयपोतः शिवालिकः अपि गुजरातस्य मुन्द्रा पोताश्रयं सुरक्षितं प्राप्तवान्। एताभ्यां द्वाभ्यां केपाभ्यां देशस्य वातेन्धन भण्डारस्य सुदृढीकरणार्थं महती सहायता मेलिष्यति। अपि च 81,000 टन परिमितम् अपरिष्कृत तैलं वहन् अन्यः भारतीयपोतः जगलाड्की अपि भारतं प्रति प्रस्थितः अस्ति। पट्टण पोत परिवहन जलमार्ग मंत्रालयस्य विशेष सचिवः राजेश कुमार सिंह ह्यः सूचितवान् यत् उपत्यकायां सर्वे भारतीय नाविकाः मालवाहक पोताश्च पूर्णतः सुरक्षिताः सन्ति। श्रीसिंहः नवदिल्ल्यां पश्चिम एशियायाः सद्यः जातस्य घटनाक्रमस्य विषये आयोजिताम् अन्तर्मन्त्रालयीय वृत्तान्तं सम्बोधयन् एतद् विज्ञापितवान्। सः अवदत् यत् विगत 24 होरासु उपत्यका क्षेत्रे स्वकार्यं सम्पाद्य 61,100 भारतीय नाविकाः सुरक्षितं भारतं प्रत्यागताः। वृत्तान्तसत्रं सम्बोधयन्ती पेट्रोलियम प्राकृतिक गैस मंत्रालयस्य संयुक्त सचिवः सुजाता शर्मा ह्यः उक्तवती यत् सम्पूर्णे देशे पेट्रोल डीजल इन्धनयोः पर्याप्तं भण्डारं विद्यते। सुजाता शर्मा अधिकं स्पष्टीकृतवती यत् सर्वकारः वाणिज्यिक एलपीजी उपभोक्तॄन् पाइन नेचुरल गैस इति अंकीय प्राकृतिक वायुं प्रति स्थानान्तरणाय निरन्तरं प्रयासं करोति। सर्वकारेण स्पष्टीकृतं यत् एलपीजी बायोमेट्रिक आधार प्रमाणीकरणं केवलं तेभ्यः ग्राहकेभ्यः अनिवार्यं वर्तते। येषाम् अद्यापि प्रमाणीकरणं न जातम्। पेट्रोलियम प्राकृतिक गैस मंत्रालयेन सामाजिक सञ्चालीय माध्यमेन सूचितं यत् एषः कोऽपि नूतन निर्देशः नास्ति, अपि तु सर्वकारस्य तस्य अभियानस्य भागः अस्ति। प्रधानमंत्री उज्ज्वला योजनायाः ग्राहकेभ्यः एषा प्रक्रिया प्रत्येकस्मिन् वित्तीय वर्षे केवलम् एकवारं करणीया भविष्यति। सा इदानीं ये ग्राहकाः प्रधानमंत्री उज्ज्वला योजनायाः अन्तर्गतं न आगच्छन्ति तथा च ये पूर्वमेव एतां प्रक्रियां पूर्णवन्तः तेभ्यः पुनः प्रमाणीकरणस्य आवश्यकता नास्ति। एलपीजी ग्राहकाणां मध्ये प्रचलितानां भ्रान्तसूचनानां निराकरणार्थं सर्वकारेण एतत् स्पष्टीकरणं निस्सारितम्। वाणिज्य उद्योग मंत्री पीयूष गोयलः उक्तवान् यत् पश्चिम एशियायां जायमानस्य संकटस्य सत्त्वेऽपि भारतस्य आर्थिक स्थितिः सुदृढा वर्तते। ह्यः लोकसभायां प्रश्नकालावधौ पूरक प्रश्नानाम् उत्तर प्रयच्छन् श्री गोयलः अवदत् यत् भारतेन सह व्यापारिक सम्बन्धान् सुदृढीकर्तुं विश्वस्मिन् उत्साहः संवर्धते। सः विश्वासं प्रकटितवान् यत् मार्च मासस्य अन्त्यपर्यन्तं भारतं स्वकीयं निर्यातस्तरं यथापूर्वं स्थापयितुं साफल्यम् अवाप्स्यति। लोकसभया ह्यः विपक्षस्य 8 सदस्यानां निलम्बनं तदा निराकृतम्, यदा सदने तत्सम्बद्धं प्रस्तावः सर्वसम्मत्या पारितः। एषः प्रस्तावः संसदीय कार्यमन्त्रिणा किरण रिजिजू इत्यमुना प्रस्तुतं, यस्मिन् सदस्यानां निलम्बनं तत्कालप्रभावेण समापयितुं प्रार्थना कृता आसीत्।
अध्यक्षः ओम बिर्ला महोदयः अवोचत् यत् परह्यः लोकसभायाः विभिन्नदलानि फ्लोर लीडर्स इति मन्त्रणायां संसदः परम्पराणां पालनेन सह सदनस्य गरिमां मर्यादां च रक्षयितुं स्वप्रतिबद्धतां पुनः प्रकटीकृतवन्तः। श्री रिजिजू एतत् प्रस्तावम् उपस्थापितवान् यदा कांग्रेस दलस्य मुख्य सचेतक के सुरेश कतिपयैः सदस्यैः अनवधानेन कृतायाः अनुशासनीय कृते खेदं प्रकटितवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रतिपादितवती यत् सर्वकारस्य प्रधानमन्त्री पोषण शक्ति निर्माण योजनायाः अन्तर्गतं बालकेभ्यः प्रदीयमानं पौष्टिकभोजनं वस्तुतः देशस्य मानव सम्पत्तौ एकः महत्वपूर्णः निवेशः वर्तते। राष्ट्रपतिः नवदिल्ल्याम् अद्य अक्षय पात्र फाउण्डेशन इति संस्थया आयोजितम् एकं विशेष कार्यक्रमं सम्बोधयन्ती आसीत्। भारतेन परह्यः रात्रौ काबुल नगरे उमीद एल्बिक्शन उपचार चिकित्सालये पाकिस्तान देशस्य वायव्य आक्रमणस्य तीव्र निन्दा कृता, यस्मिन् 400 निर्देशजनानां मृत्युः अभवत्। विदेश मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः एकस्मिन् वक्तव्ये अवदत् यत् हिंसायाः एतत् कातरपूर्णम् अमानवीयं च कृत्यं येन चिकित्सालय सदृशे स्थाने बृहत् संख्यायां सामान्य नागरिकाणां प्राणाः अपहृताः कदापि सैन्यलक्ष्यमिति रूपेण न समर्थयितुं शक्यते। सः अग्रे अवदत् यत् पाकिस्तानः सम्प्रति एतं नरसंहारं सैन्याभियानस्य रूपं दातुं प्रयतते। प्रवक्तुः अनुसारं पाकिस्तानस्य एतत् घृणितम् आक्रमणम् अफगानिस्तानस्य सार्वभौमिकतायाः उपरि प्रत्यक्षप्रहारः अस्ति, यत् क्षेत्रस्य शान्ति स्थिरताभ्यां कृते साक्षात् संकटः वर्तते इति वार्ताः। धन्यवादाः।